Namaste devotees. Today it is a very special Guruvar because today a very auspicious yoga named Siddhi Yoga has come. So I have chanted a very powerful Guru Brahaspati mantra today. By listening to this powerful mantra for 108 times each with devotion in the morning and evening today, success and prosperity will be obtained. All wishes will be fulfilled. Guru Bala will be obtained and Punya Phala will be obtained. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. बृहस्पतिः काश्यपेयो दयावान् शुभलक्षणः। बृहस्पतिः सुराचार्यो देवासुर। बृहस्पतिः काश्यपेयो दयावान् शुभलक्षणः। बृहस्पतिः सुराचार्यो देवासुरसुपूजितः। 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 बृहस्पतिः काश्यपेयो दयावान् शुभलक्षणः। बृहस्पतिः सुराचार्यो देवासुरसुपूजितः।